प्रधानमंत्री नरेन्द्र मोदी नववर्षस्य प्रथमे दिवसे अद्य षड् राज्याणां षड् नगरेभ्यः षड् आवासीय परियोजनाः उपायनीक्रियन्ते। इदं हि लाइट हाउस इति प्रकाशस्तंभ परियोजना रूपेण ख्याता। अफोर्डेबल सस्टेनेबल हाउसिंग एक्सलरेटर्स इत्यस्य विजेतृभ्यः पुरस्कारान् अपि प्रदास्यते। नूतनोत्साहेन साकं एकविंशत्यधिकविंशतिशताब्दीकस्य स्वागतं विधीयते। देशस्य नैकेषु राज्येषु रात्रौ एकादशवादनात् प्रातः षड्वादनं यावत् निषेधाज्ञा प्रवर्तिता। कोरोना संक्रमणावधौ नववर्षस्य स्वागतं अखिलेऽपि विश्वे। पर्वतीय क्षेत्रेषु हिमपात कारणेन राष्ट्रीय राजधानी क्षेत्रं निकषा शीत प्रकोपः विवर्धितः। दिल्ल्याः प्रातःकाले तुषारः। पंजाब हरियाणा राजस्थानेषु श्वः वृष्टिः सम्भाव्यते। भारत बायोटेक सीरम फाइजर समेतं नैकैः समवायैः कोरोना सूच्यौषधाय अनुमत्यै विशेषज्ञानाम् उपवेशनम् अद्य। आगामी मई मासस्य पंचम दिनांकात् आरभ्य केन्द्रीय माध्यमिक परीक्षा मण्डलस्य परीक्षा। यूरोपीय यूनियन तह बहिर्भूतं ब्रिटेनं। प्रधानमन्त्रिणा संसदाय धन्यवादः ज्ञापितः। अभिवादये अहमस्मि रचा। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणे अस्मिन्। भवद्भ्यः प्रियदर्शकेभ्यः आंग्ल नववर्षस्य कोटिशः शुभकामनाः। अथ वार्ताः विस्तरेण। नववर्षस्य प्रथमे दिवसे अद्य षड् राज्याणां षड् नगरेभ्यः षड् आवासीय परियोजनाः उपायनीक्रियन्ते। इदं हि लाइट हाउस इति प्रकाशस्तंभ परियोजना रूपेण ख्याता। प्रधानमंत्री नरेन्द्र मोदी ऐषमः भारतीय वैश्विकावास प्रौद्योगिक समाह्वानम् इत्येतदन्तर्गतम् आवासीय परियोजनायाः अस्याः आधारं संस्थापयिष्यते। अवधेयास्पदं तथ्यमिदं यत् प्रकाशस्तंभ परियोजना परियोजनेयं देशस्य निर्माणक्षेत्रे ऐदं प्राथम्येन वैश्विक प्रौद्योगिकीनां सामग्रीणां प्रक्रियाणां च उत्कृष्टतमं स्वरूपं प्रदर्शयति। परियोजनेयं भारतीय वैश्विकावास प्रौद्योगिक्यन्तर्गतं परिचाल्यते, यदि आवास निर्माण क्षेत्रे अभिनव प्रौद्योगिक्याः प्रवर्तनाय समग्र परिवेश निर्माण परिकल्पनां विदधाति। इंदौर राजकोट चेन्नई रांची अगरतला लखनऊ नगराणि समाविशन्ते। प्रत्येकं नगरेषु सहस्र आवास गृहाणि विनिर्मीयन्ते। सममेव प्रधानमंत्री अफोर्डेबल सस्टेनेबल हाउसिंग एक्सलरेटर्स इत्यस्य विजेतृभ्यः पुरस्कारान् अपि प्रदास्यते। अशेषे हि देशे कोरोना संक्रमणस्य काले नववर्षस्य स्वागतं विधीयते। संक्रमणकाले जनसम्मर्दं अवरोद्धुं नैकेषु राज्येषु रात्रिकालतः निषेधाज्ञा प्रवर्तिता। अद्य रात्रिकालं यावत् निषेधाज्ञा एषा यथावस्थं प्रवर्तिता स्थास्यति। दिल्ल्याम् आपत् प्रबन्धन प्राधिकरणेन ह्यः रात्रौ एकादशवादनतः अद्य प्रातः षड्वादनं यावत् अपि च अद्य रात्रौ एकादशवादनतः श्वः प्रातः षड्वादनं यावत् रात्रिकालिकी निषेधाज्ञा प्रवर्तिता अस्ति। अनेन सहैव अधुना सार्वजनिक स्थलेषु न खलु पञ्चसंख्याकाः जनाः एकत्रितः स्थास्यन्ति, नैव च सार्वजनिक स्थलेषु नववर्षस्य आयोजनं विधास्यते। निषेधाज्ञावधौ अन्ताराज्यीयं गमनागमनं यथावस्थं प्रवर्तयिष्यते। अवधेयमस्ति यत् आपत् प्रबन्धन प्राधिकरणेन अस्य कारणं कोरोना संक्रमणस्य अभिनव शक्तिरूपः प्रतिपादितः, यदि जनसम्मर्द कारणेन विवर्धते इति। गुजरात राज्ये कोरोना इति वैश्विक संक्रमणावधानता पर निर्णय अभी स्वीकृत। तत्र ही अस्य मासस्य प्रथम दिनांकादारभ्य चतुर्दश दिनांकं यावत् रात्रिकाले दशवादनात् प्रातः षड्वादनं यावत् निषेधाज्ञा प्रवर्तनाय उद्घुष्टम् अस्ति प्रशासनेन। एतेषु अहमदाबाद वडोदरा राजकोट सूरत नगराणि समाविशन्ति। कोरोना संक्रमणं निध्याय केरल प्रशासनेन अपि सार्वजनिक कार्यक्रमः प्रतिबन्धितः। नववर्षस्य कार्यक्रमः रात्रि दशवादनं यावत् समापयितुं विनिर्दिष्टाः। आरक्षिबलं काठोर्येण एतन्नियमपालनं कारयति।
अपि च मुम्बईनगरे अपि ह्यः रात्रौ एकादशवादनात् प्रातः षड्वादनं यावत् चतुश्चत्वारिंशदधिक निषेधाज्ञा अस्ति प्रवर्तिता। अनेन सहैव सार्वजनिक स्थलेषु जनसम्मर्दः अपाक्रियते। अनेन सहैव भोजनालयाः, मधुशालाः, यात्रिविश्रमालयाश्च अपि नद्धाः। कुशाग्रबुद्धिपरिचायकं, मुखनासिकाच्छादनं, सामाजिकदौर्यानुपालनं च आवश्यकमस्ति। निषेधाज्ञा प्रवर्तनाय बृहन्मात्रायाम् आरक्षिबलम् अस्ति कार्यरतम्। कोरोना इति वैश्विकं संक्रमणं परांगमुखीकर्तुं प्रशासनस्य पूर्वं स्वीकृताः कठोर पदक्षेपाः साम्प्रतं फलान्विताः जाजायन्ते। देशे अनारतं प्रत्यवाप्तिमितौ परिष्कारः समभिवर्ध्य प्रतिशतं 0.4.96% जाजायत। स्वास्थ्य परिवार कल्याण मंत्रालयानुसारं देशे साम्प्रतं यावत् 60,898,00,000 जनाः स्वस्थीभूताः। विगते अहोरात्रे 39,100,26,000 संख्याकाः जनाः आरोग्यं प्राप्य सकुशलं गृहं उपेताः सूच्यन्ते। देशे मृत्युमितिः अपचीय 45.1% यावत् संवृत्ता। भारतीय चिकित्सा अनुसंधान परिषद अनुसारेण देशे दिसंबर मासस्य 30 दिनांकं यावत् आहत्य 47,249,000+ 2,70,000 प्रतिदर्श परीक्षणानि समनुष्ठितानि। येषु दिसंबर मासस्य 30 दिनांके 44,200+ 2,70,000 प्रतिदर्श परीक्षणानि पंजीकृतानि। देशस्य उदीच्य भागः शीतप्रकोपेन अस्ति संत्रस्तः। पर्वतीय क्षेत्रेषु हिमपात कारणेन समतल प्रदेशेषु शीतलहरी विवर्धिता। ऋतुविज्ञान विभागेन संसूचितं यत् उत्तर भारतस्य अत्यधिक क्षेत्रेषु आगामी दिनद्वयं यावत् शीतप्रकोपः अतोऽपि विवर्धयिष्यते। दिल्ल्यां ह्यः न्यूनतम तापमानांकः 3.3°C मितः अंकितः। पर्वतीय क्षेत्राणि हिमाच्छादितानि सन्ति। पंजाब राज्यस्य लुधियाना अमृतसर नगरयोः अपि शीतप्रकोपः यथावत् प्रवर्तते। वार्ता संस्करणमेत सम्पद्यते अधुना। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।